सरस्वतीं नमस्यामि चेतनानां हृदयस्थितां कंठस्थां पद्मयोनेस्तु हिमाकरप्रियास्पदां मथितां वरदां शुद्धां वीणाहस्तवरप्रदां यें मन्त्रप्रियां ह्रीं ह्रीं कुमतीध्वंसकारिणीं सुप्रकाशां निरालम्बाम् अज्ञानतिमिरापहां शुक्लां मोक्षप्रदां रम्यां शुभांगां शोभनप्रदां पद्मोपविष्टां कुण्डलिनीं शुक्लवर्णां मनोरमाम् आदित्यमण्डले लीनां प्रणमामि हरिप्रियाम् इति मासं स्तुतानेन वागीशेन महात्मना आत्मानं दर्शयामास शरदिन्दुसमप्रभाम्। श्री सरस्वत्युवाच वरं वृणीष्व भद्रं ते यत्ते मनसि वर्तते। श्री बृहस्पत्युवाच वरदा यदि मे देवी सम्यक् ज्ञानं प्रयच्छ मे। श्री सरस्वत्युवाच इदं ते निर्मलं ज्ञानम् अज्ञानतिमिरापहम् स्तोत्रेणानेन मां स्तौति सम्यग् वेदविदो नरः लभते परमं ज्ञानं मम तुल्यपराक्रमम्। त्रिसन्ध्यं यः पठेन्नित्यं यस्तिद्वदं जपते सदा तेषां कण्ठे सदा वासं करिष्यामि न संशयः।